कुटुम्बस्त्वमात्वा मित्रपुत्रा प्रेक्षे मावेर्मा संवित्ता मात्वा इन्द्रं धूपमाग्रावयामि भूर्भुवस्सुवाः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितः प्रचोदयात् सत्यं दुर्गेण परिणञ्चामि अमृतोपस्तरणमसि बोधनं कुर्वते परमेष्टिवा येषः यतो धनः परमाणेवैनग्श्रियं गमयति यन्तो नतयो वृडन्तु वृद्धिन्यात् वित्तलाभोदयो भवन्तु अन्नपदामो धनपदा मामिक्षपदा दैढागं राजा भूजातं प्रजापते नत्पते तान् निन्यो विश्वा जातानि पठितां भूवैक्कामास्ते जुहमस्तन्नो सुवयज्ञस्यामतयोरीणां ब्राह्मीस्वा माहेश्वरीस्वा कुमारीस्वा वैष्णवीस्वा वाराह्यीस्वा इन्द्राण्यीस्वा एतत् सर्वं यदावाहं निवेद्यानन्तरं नालिकेरगण्डकदलीफलताम्बूलादिकम् एतत् सर्वं महानिवेद्यं नालिकेरान्नम् अमृतोपहारम् कामायी स्वाहा जट्टायी स्वाहा रौद्री स्वाहा काली स्वाहा कलविकरण्णी स्वाहा बलविकरण्णी स्वाहा महादेवी स्वाहा निवेद्यानन्तरं निवेदयामि आगमनं समर्पयामि नक्षत्रेभ्यो नमः अग्निर्नपादकृत्तिकाः नक्षत्रं देवमिन्द्रियं विदमासां विचक्षणम् अभिजासंजुहोदना रस्यभान्तरत्नयो यत्केतवाः यस्येमा विश्वा भुवनानि सर्वादकृत्तिकाभिरभिसंवसानः अग्निर्नो देवस्तु विदेददातु पुण्यन्नक्षत्रमभिषं विषाम मानोहरातिरकसकं साकन्ने तत्रस्तराजावरणोऽपि राजः नक्षत्रानागं सुतभिषक्प्रसिद्धः तौ देवेभ्यः प्रणतो दीर्घमायुः महादेवी वराक्यम्बिकायै नमो नमः नक्षत्रदीपं दर्शयामि दिवानन्द